स्वाहा। ॐ एकपादाय स्वाहा। ॐ भीमरूपाय स्वाहा। खेचराय नमः स्वाहा। ॐ तलवासने नमः स्वाहा। आवती में लेट लाठी तो नहीं, लेट लाठी तो नहीं होती। मैं फिर आराम से बोल रहा हूँ, मतलब आओ तो दे पा रहे हो ना मैंने अच्छे से। अब सोचा देव माता की। ओम माता जी का ध्यान करें सब भैया हाथ जोड़ के। ओम अम्बा शाम्भवी चंद्रमेलु परिणामा पार्वती काली हेमवती शिवा त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्य लक्ष्मी प्रदा चिद्रूपा परदेवता भगवती श्री राजराजेश्वरी। हाँ, आहुति के लिए तैयार हो जाओ हम सब। ओम अम्बे अम्बे किम्बालिके नमः कृष्ण सतसुखः सुभद्रिकां कान्तिलवासिनीं नमः। ओम महाकाल्यै नमः स्वाहा। ओम श्री सती लक्ष्मी शुभदा बहोरात्रे पार्श्वे नक्षत्राणि ब्रह्मशिनो व्याप्तं विष्णुनिखाणाभं वैखाण सर्वलोकं वैखाणः। ओम महालक्ष्मी नमः स्वाहा। हाँ, ओम पावकारा सरस्वती राजे दुर्गावजावती किं विष्णुविद्यावसुः। ओम महासरस्वती नमः स्वाहा। ओम गजाननाय नमः स्वाहा। ओम सिंह नमः स्वाहा। ओम वृंदास्यै नमः स्वाहा। ओम काकतुंडकाय नमः स्वाहा। ओम उष्णग्रीवाय नमः स्वाहा। ओम हयग्रीवाय नमः स्वाहा। ओम वराहाय नमः स्वाहा। ओम शर्वणाय नमः स्वाहा। ओम उल्लिकाय नमः स्वाहा। ओम मयूर्यै नमः स्वाहा। ओम विकटनाय नमः स्वाहा। अष्टवक्राय नमः स्वाहा। कोटलाक्षस्यै नमः स्वाहा। ओम ध्वजाय नमः स्वाहा। ओम विकटलोचनाय नमः स्वाहा। ओम शुक्रोदर्यै नमः स्वाहा। ओम लज्जाय नमः स्वाहा। स्वदृष्टाय नमः स्वाहा। ओम बलरामाय नमः स्वाहा। ओम राक्षस्यै नमः स्वाहा। ओम केकराक्षस्यै नमः स्वाहा। ओम बृहत्पिंडकाय नमः स्वाहा। ओम कपालहस्ताय नमः स्वाहा। ओम रक्ताक्षै नमः स्वाहा। ओम सुख्यै नमः स्वाहा। ओम श्रीन्यै नमः स्वाहा। ओम कपोतिकाय नमः स्वाहा। ओम दण्डहस्ताय नमः स्वाहा। प्रचंडाय नमः स्वाहा। ओम चंद्रविक्रमाय नमः स्वाहा। ओम शिशुभ्रै नमः स्वाहा। ओम पापहन्यै नमः स्वाहा। ओम काल्यै नमः स्वाहा। ओम वज्रपाण्यै नमः स्वाहा। ओम वसाधयाय नमः स्वाहा। ओम गर्भवक्षाय नमः स्वाहा। ओम समहस्ताय नमः स्वाहा। ओम अंतर्मालिन्यै नमः स्वाहा। शूलकेश्यै नमः स्वाहा। मृत्कुक्षै नमः स्वाहा। ओम सर्पास्यै नमः स्वाहा। प्रेतवामाय नमः स्वाहा। दन्तशुक्राय नमः स्वाहा। पुष्यै नमः स्वाहा। मृगशीर्षाय नमः स्वाहा। वृषारणाय नमः स्वाहा। व्यासास्यै नमः स्वाहा। ओम धूमने नमः स्वाहा। ओम व्योमकर्षणदृश्ये नमः स्वाहा। ओम ताटिन्यै नमः स्वाहा। ओम शोषणी नमः स्वाहा। ओम कोटराक्षस्यै नमः स्वाहा। पूर्वासिकाय नमः स्वाहा। विद्युत्प्रभाय नमः स्वाहा। बलाक्षस्यै नमः स्वाहा। ओम वारदाय नमः स्वाहा। ओम कटपूतनाय नमः स्वाहा। ओम अट्टाट्टासाय नमः स्वाहा। ओम कामाक्षय नमः स्वाहा। ओम मृगाक्षय नमः स्वाहा। ओम मृगलोचनाय नमः स्वाहा। ओम योगे योगे परस्परं भागे भागे हवामहे तथा इंद्रमूर्तये सुरे स्वाहा। एक बार आचमन छोड़ दे सामने। अनेन कृतेन होमेन श्री महाकाली महालक्ष्मी महासरस्वती गजानन सकल षष्ठी योग में मात्रा प्रियंता नमः। एक बार फिर छोड़ दे सामने, दादा जन छोड़ दे सामने एक बार। ठीक है। ॐ महेन्द्रसुन्दराङ्गस्मदेवास्परं एतारमग्नेः एवं मे मन्त्रस्य विश्वाननं क्षेत्रादित्याय देवा। ॐ क्षेत्रपालाय नमः स्वाहा।